प्रिय प्रेक्षकाः नमस्ते। अत्र श्री कल्याणवर्मण विरचितात् सारावली नामकात् ग्रन्थात् 19विंशतितम अध्यायात् समुद्धृतः 8मः श्लोकः अत्र अहं पठामि। प्रायो दरिद्रदुःखी मूर्खः षट्पञ्चसंयुतैः विहगैः अन्योन्यदर्शनादपि फलमेतत् कन्दला प्राहुः। अत्र श्लोकस्य सारांशश्च ईदृशरीत्या आचार्यः स्पष्टीकरोति। अत्र आचार्यः इत्थं वदति, अत्र पञ्चग्रहैः अथवा षड्ग्रहैः सहितैः ग्रहैः जातः नरः कीदृशः भवति इति आचार्यः अत्र स्पष्टरूपेण वदति। अत्र पञ्चग्रहयोगे अथवा षड्ग्रहयोगे जातः नरः प्रायः दरिद्रः भवति। प्रायशः सः अकिञ्चनः भवति, अस्य दारिद्र्यमेव वर्तते। पुनः सः दुःखी भवति, दुःखमस्य अस्ति इति दुःखी, सः दुःखार्तः भवति। पुनः सः मूर्खः भवति, मूर्खस्वभावयुक्तः भवति इत्यर्थः। सर्वेपि आचार्याः अत्र पञ्चग्रह अथवा षड्ग्रहयोगैः जातः नरः अस्य अवस्था ईदृशा भवति इति पूर्वाचार्याः अपि वदन्ति इति अत्र अनेन श्लोकेन सारावलीकारः स्पष्टीकरोति। धन्यवादः।